ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहरतिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र उत्तरकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 20 पाठः गतपाठः प्रवृत्तः। अस्मिन् 20 पाठे तत्र सर्वादौ तावत् समासेनैं पूर्वे क्तो ल्यपु इति सूत्रस्य उदाहरणानि दृष्टानि। प्रकृत्य इत्यत्र तुगागमः भवति इत्युक्तं। पुनः अनै इति किमर्थमुच्यते इति कृत्वा इति चेत् अकृत्वा इत्यादिषु अपि ल्यप् यथा न स्यात् तदर्थम् इत्युक्तं। ततः उक्तं पर्युदासाश्रयणात् न इह परमकृत्वा इति नाम तत्र नै भिन्नश्चेत् किञ्चन अव्ययमेव अपेक्षितम् इति पर्युदाससदृग्राही इति कृत्वा ततः षत्वतुकोरसिद्धः इति अग्रिमं सूत्रं पठितं। षत्वे तुकि च कर्तव्ये एकादेशशास्त्रम् असिद्धं स्यात् इति सूत्रस्य अर्थः दृष्टः। तस्य फलं तु कोऽसिचत् इत्यत्र षत्वं न भवति। अधीत्य प्रेत्य इत्यत्र च ह्रस्वस्य पितिकृति तुक् इति तुगागमः भवति। ततश्च वाल्यपि इति अग्रिमं सूत्रम् अस्माभिः पठितम्। अनुदात्तोपदेशानां वनतितनोत्यादीनाम् अनुनासिकलोपो वा स्यात् ल्यपि इति। एषा च विभाषा व्यवस्थितविभाषा भवति इत्युक्तम्। अतः तेन मान्तानिटां वा नान्तानिटां वनादिनां च नित्यं तत्र न लोपः भवति, अनुनासिकलोपः भवति इति व्यवस्थितविभाषया अयं निर्णयः क्रियते। आगत्य, आगम्य, प्रणत्य, प्रणम्य, प्रहत्य, प्रमत्य, प्रवत्य, वितत्य इमानि रूपाणि दृष्टानि। ततः विधाय, प्रधाय, प्रखन्य, प्रस्थाय, प्रक्रम्य, आपृच्छ्य, प्रदीव्य इत्यादिषु तत्र इत्वादीनि कार्याणि न प्रवर्तन्ते इत्यर्थं तत्र विशेषः उक्तः यत् अन्तरङ्गानपि विधीन् बहिरङ्गो ल्यब् बाधते। तत्र च जग्धिविधौ ल्यब् ग्रहणात् एषा परिभाषा ज्ञाप्यते। अदो जग्धिर्ल्यप् तिकिति, अन्यथा अदो जग्धि तिकिति इति एव सूत्रे सिद्धे तत्र इत्येव तत्र प्रयोजने सिद्धे ल्यब् ग्रहणं कुतः इति चेत् ल्यब् ग्रहणं तत्र व्यर्थं सत् एतं न्यायं ज्ञापयति यत् अन्तरङ्गानपि विधीन् बहिरङ्गः ल्यब् बाधते। अतः तत्र बहिरङ्गः ल्यप् आदौ इत्वादीन् विधीन् प्रबाध्य प्रवर्तते इति तत्र सर्वेषु अपि उदाहरणेषु अस्माभिः प्रयोजनं विस्तरेण तत्र दृष्टम्। ततः अग्रे सूत्रं पठितं न ल्यपि, ल्यपि परे घुमास्थादेः ईत्वं न भवति इति। ततः प्रधाय, प्रमाय, प्रगाय, प्रपाय, प्रहाय, प्रसाय एतेषु प्राप्तम् ईत्वं न ल्यपि इत्यनेन निषिद्धं ल्यपि परतः। ततः मीनाति मिनोति दीङान् ल्यपि च इति आत्वं भवति। प्रमाय, निमाय, उपदाय इत्यादीनि उदाहरणानि तत्र दृष्टानि। ततः विभाषा लीयते इति विकल्पेन आत्वमत्र स्मारितं। विलाय, विलीय इति साधितं। पुनः ण्यन्तात् अपि ल्यबन्तस्य व्यवस्था दृष्टा। तत्र णिलोपहणिर्णिट् इत्यनेन विशेषः भवति। उत्तार्य, विचार्य इत्यादीनि चापि उदाहरणानि तत्र दृष्टानि। ततः ल्यपि लघुपूर्वात् इति अग्रिमं सूत्रम् अस्माभिः पठितं। लघुपूर्वात् परस्य णेः अयादेशः स्यात् ल्यपि इति सूत्रस्य अर्थः दृष्टः। तत्र विगणय्य, प्रणमय्य
इति रूपद्वयं दृष्टं। ततः यङ्नुवन्तात् णियन्तात् ल्यपि परतः प्रबेभिदय्य इति रूपं दृष्टं। ततः लघुपूर्वात् किम् इति सम्प्रदार्या इत्यत्र लघुपूर्वकत्वं णेः न भवति इति कृत्वा अयादेशः अपि तत्र न भवति, अपि तु णेरणिटि इत्यनेन लोप एव भवति इति तत्र अस्माभिः दृष्टम्। इति इमानि सूत्राणि गते पाठे अस्माभिः पठितानि। गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थम् आसन्, ताः सकृत् पठित्वा अग्रे वयं गमिष्यामः। तत्र विभाषा लीयते रिति णिलोप इति उत्पूर्वात् तृधातोर्णिचि वृद्धौ रपरत्वे उत्तारि इति रूपं, विपूर्वात् चरधातोर्णिचि उपधा वृद्धौ विचारीति रूपं, ताभ्यां तो ल्यपि णिलोप इत्यर्थः। ल्यपि लघुपूर्वात् णेरण्यटि इति णेरिति अयामन्ताल्वाय्य इति अय इति चानुवर्तते। तदाह लघुपूर्वादिति लघुः पूर्वो यस्माद्वर्णादिति विग्रहः। णिलोपापवादः विगणयेति गणसंख्याने चुरादिः कथादिरदन्तः तस्मात् णिच् अतो लोपः त्वो ल्यपि णेरयादेशः प्रभेभिधय्येति भिदधातोर्यङि गुणो यङ्लुकोः इत्यभ्यासस्य गुणः जष्त्वं यस्य हलः इति यकारलोपः अतो लोपः तो ल्यपि णेरयादेशः इति एतावत्पर्यन्तं व्याख्याभागञ्च वयं गते पाठे पठितवन्तः। अयम् अस्माकं क्रमे 20तमः पाठः उत्तरकृदन्तप्रकरणस्य अस्य प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे 21तमः पाठः अस्य उत्तरकृदन्तप्रकरणस्य आरब्धः भवति। तत्र अग्रे सूत्रं पठनीयं वर्तते। अयादेशः यः अत्र षष्ठाध्याये आरब्धः वर्तते, अयामन्ताल्वाय्येतन विष्णुषु इत्यतः आरभ्य, तत्तु सूत्रं पूर्वं पठितं, परन्तु ल्यपि लघुपूर्वादिति ह्यः यत् सूत्रं पठितं तस्मिन्नेव क्रमे अग्रे विकल्पः आपधातुमादाय उच्यमानः वर्तते। अतः अग्रिमं सूत्रम् अधुना पठामः। तत्र मूले व्याख्यायाञ्च सूत्रं दृश्यते विभाषापः इति। तत्र विभाषा इति प्रथमान्तं पदं भवति, स्त्रियां प्रथमाविभक्तेः एकवचनान्तं भवति। वा इति क्षन्तव्यः, आपः इति पञ्चम्यन्तं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। तत्र ल्यपि लघुपूर्वात् इत्यतः ल्यपि इति अनुवर्तते। अयामन्ताल्वाय्येतन विष्णुषु इति सूत्रात् अय इति अनुवर्तते। णेरणिटि इत्यतः च णेः इति अनुवर्तते। अतः सूत्रार्थः द्रष्टव्यः। तत्र व्याख्याता किं कथयति इति चेत् लघुपूर्वत्वाभावात् पूर्वेण अप्राप्ते विभाषेयं, नाम पूर्वेण प्राप्यते, अतः एषा विभाषा उच्यते। अस्तु, मूले सूत्रार्थः दृश्यते आप्तेः णेः अयादेशः वा स्यात् ल्यपि। सम्यक्। आप्नोतेः क्षन्तव्यः, आप्नोतेः नाम आपधातुः यः वर्तते स्वादिस्थः, तस्मात् णेः अयादेशः विकल्पेन भवति यदा परतः ल्यप् भवति इति। तर्हि तत्र प्रापय्य, प्राप्य, प्रपूर्वकात् आपधातोः क्त्वा तस्य ल्यप्, समासेन पूर्वयुक्तो ल्यप्, क्त्वा विधिः तु पूर्वं पठितः एव समानकर्तृकयोः पूर्वकाले इत्यादिः। ततः प्रकृते परन्तु वस्तुतः ल्यपः अपि पूर्वम् अत्र णिच् खलु आनेयः। अतः प्रपूर्वकात् वस्तुतः आपधातोः आदौ अत्र णिच्, केन हेतुमति च, हेतुमण्णिच्। सम्यक्। तच्च अस्माभिः पूर्वं पठितमेव वर्तते। अतः आपि, तर्हि प्रपूर्वकत्वमपि ग्राह्यं, प्र आपि य। तर्हि अस्य
एक इकारस्य नाम णिचः णिज्रूपस्य इकारस्य विकल्पेन अयादेशः यस्मिन् पक्षे भवति तत्र प्रापय्य इति भवति। ततश्च प्राप्य इत्यपि भवति। अतः ण्यर्थे उभयथापि प्रयोगः वर्तते। प्रापय्य प्राप्य इति उभयथापि प्रयोक्तुं शक्यते। सम्यक् इति एतावानेव विशेषः अत्र वर्तते। ततः अग्रिमं सूत्रं पठामः। क्षियः इति तत्र क्षियः इति पञ्चमी विभक्तेः एकवचनान्तं नैव षष्ठी विभक्तेः एकवचनान्तं रूपं भवति। समीचीनम्। तत्र इदं षष्ठमेव सूत्रं वर्तते। व्याख्याता कथयति ल्यपिलघुपूर्वात् इत्यतः ल्यपि इति युप्लुवोर् दीर्घश्छन्दसि इत्यतः दीर्घ इति जानो वर्तते। तदाह क्षियो ल्यपीति मूले पश्यन्तु। क्षियः ल्यपि दीर्घः स्यात्। सम्यक् एवं खलु। तर्हि किं सम्पन्नं? प्रपूर्वकत्वात् क्षिधातोः क्त्वा तस्य ल्यप् दीर्घो भवति। प्रक्षीय इति अत्र रूपं भवति। सम्यक् इत्यस्ति। क्षिक्षयार्थकः अयं धातुः। एतावानेव विशेषः अत्र सूत्रे भवति। अग्रिमं सूत्रम् अधुना पठामः। सूत्रं दृश्यते ल्यपि च इति। सम्यक् ल्यपि इति सप्तम्यन्तं भवति। च इति तु अव्ययपदं भवति। तत्र प्रथमे पादे नाम षष्ठस्य प्रथमे पादे इदं सूत्रं भवति। व्याख्याता कथयति व्ययः इति सूत्रम् अनुवर्तते। न सम्प्रसारणम् इत्यतः न सम्प्रसारणम् इति च तदाह व्ययो ल्यपीति मूले। व्ययः ल्यपि सम्प्रसारणं न स्यात् नाम तदेव ल्यप् सम्बद्धानि कार्याणि सर्वाणि अपि अत्र यथासम्भवं यावत् शक्यम् आनेतुं यतमानः अस्ति ग्रन्थकारः। यतः ल्यपः प्रसङ्गः एवं खलु। तर्हि सम्प्रसारणं न भवति। किं रूपं? प्रवाय कथयति व्याख्याता प्रवायेति मेयतन्तुसन्ताने क्तो ल्यप्। सम्यक् आदे च उपदेशे इति आत्वं नाम एकारस्य स्थाने आ भवति। अतः प्रवाय इति भवति। मेयतन्तुसन्ताने इति धातुः प्रसिद्धः खलु। व्याख्याता कथयति इह ग्रहिज्या वै व्यधिवष्टि वचति इति सम्प्रसारणं न। सम्यक् अस्तु। अस्मिन्नेव दीर्घक्रमे अग्रिमं सूत्रं साक्षात् अव्यवहितमेव अग्रिमं सूत्रम् अत्र उच्यमानं वर्तते। तत्र सूत्रं भवति ज्यश्च इति। सम्यक् तत्र ज्यः षष्ठ्यन्तं भवति। च इति अव्ययपदं भवति। ल्यपि च इत्यतः ल्यपित्यनुवर्तते। न सम्प्रसारणम् इत्यतः न सम्प्रसारणम् इति द्वयोः पदयोः अनुवर्तनं भवति। तत्र व्याख्याता सूत्रार्थं कथयति ज्याधातोः ल्यपि सम्प्रसारणं न स्यादित्यर्थः। सम्यक् अतः तत्र प्रज्याय तत्रापि कथयति इह ग्रहिज्या अस्ति खलु। ग्रहिज्या वैवदिवष्टि इति सम्प्रसारणं न। अतः ज्या इति तथैव तिष्ठति। प्रज्या क्त्वा तस्य स्थाने ल्यप् प्रज्याय इति भवति। सम्यक् ज्या वयोहानुम् इति धातुः प्रसिद्धः अस्माभिः पठितः खलु। अस्तु। अग्रे सूत्रं भवति व्यश्च। सम्यक् तत्र व्यः इति षष्ठ्यन्तं भवति। षष्ठी विभक्तेः
एकवचनान्तं भवति। च इति अव्ययपदं भवति। अत्रापि पूर्ववत् अनुवृत्तयः वर्तन्ते। ल्यपि च इत्यतः ल्यपि न सम्प्रसारणे सम्प्रसारणम् इत्यतः न सम्प्रसारणम् इति च अनुवर्तते। सम्यक्। ततः तत्र सूत्रार्थः व्याख्यात्र उच्यते। व्येयो ल्यपि नाम व्यः व्ये इत्येतस्य षष्ठ्यन्ततया तत्र आत्वानन्तरं रूपम् उक्तं वर्तते। व्यः इति कथयति। ज्ञेयः ल्यपि सम्प्रसारणं नेत्यर्थः। ल्यपि परतः सम्प्रसारणं न भवति इत्युच्यते। तत्र उपव्याय इति उदाह्रियते। उपपूर्वकात् ये धातोः क्त्वा प्रत्ययः तस्य ल्यप् भवति। तदेव व्याख्याता कथयति। संवरणे क्तो ल्यपि नाम इत्यस्मात् इति अध्याहार्यं। संवरणे इत्येतस्मात् क्त्वा यः वर्तते तस्य क्त्वः स्थाने ल्यपि आदेशः इति आत्वम्। आदेश उपदेशेष्टि इत्यनेन आत्वं भवति। अतः प्रकृते उपव्याय इति रूपं सिद्धं भवति। सम्यक्। क्तः ल्यप् तु अपेक्षितः एव। तथा एव व्यश्च इत्येतस्य प्रवृत्तिर्भवति। भवतु नाम व्याख्याता कथयति। ग्रहिज्या वै इति सम्प्रसारणं न भवतु। अग्रे इदानीं सूत्रं पठामः। सूत्रं भवति अव्यवहितमेव साक्षात् अग्रिमं वर्तते। अष्टाध्यायीस्थं सूत्रं विभाषा परेः इति। सम्यक्। तर्हि तत्र विभाषा इति प्रथमान्तं भवति। परेः इति च तत्र पञ्चम्यन्तं भवति। पञ्चमी विभक्तेः एकवचनान्तं भवति। सम्यक्। आम्। प्रकृते ल्यपि च इत्येतस्मात् ल्यपित्यनुवर्तते। न सम्प्रसारणे सम्प्रसारणम् इत्यतः न सम्प्रसारणम् इति च अनुवर्तते। व्यश्च इत्यतः व्यः इति च अनुवर्तते। सम्यक्। ततः सूत्रार्थः उच्यते। व्यः इति ल्यपीति सम्प्रसारणम् इति च अनुवर्तते। भवतु तद् व्याख्यात्र उक्तम् अस्माभिरपि उक्तं। तदाह परेर्व्येयः इति मूलसूत्रार्थः द्रष्टव्यः। परेर्व्येयः नाम परि इत्येतस्मात् परतः व्ये इति यः धातुः वर्तते तस्य वा सम्प्रसारणं स्याल्लपि। विकल्पेन सम्प्रसारणं भवति यदा ल्यपु परतः भवति तदा। सम्यक् इत्यस्ति। तर्हि व्याख्याता अपि किमपि कथयन्नस्ति। परिपूर्वात् ज्ञेयः क्तो ल्यपि यकारस्य सम्प्रसारणे पूर्वरूपे च कृते परि विय इति स्थिते आह। सम्यक्। पूर्वरूपे सति नाम सम्प्रसारणपक्षे इदं चिन्तनं। परि विय इति स्थिते आह। तुकम् इति मूले पश्यन्तु। तुकं बाधित्वा परत्वात् हलः इति दीर्घः। एवं खलु। अतः परिवीय इति रूपं भवति। क्व सम्प्रसारणपक्षे। सम्प्रसारणाभावपक्षे तु तत्र आत्वं भवति। आदेश उपदेशेष्टि इत्यनेन। अतः परिव्याय यथा उपव्याय इति साधितं खलु तद्वत् परिव्याय। भाषापरेः इत्यत्र व्यश्च इत्यतः व्यः इत्यपि अनुवर्तते इत्यपि स्मर्तव्यं। सम्यक्। अस्तु। नाम ज्ञेयधातोः एव अत्र विकल्पः परि इत्येतस्मात् परतः उक्तः वर्तते। कस्य सम्प्रसारणस्य विकल्पः। समीचीनं। व्याख्याता कथमिति मूले पङ्क्तिं पश्यामः। कथं मुखं व्यादाय स्वपिति एवं खलु नेत्रे निमील्य हसति इति तत्र व्याख्याता कथयति। स्वापकाले एव मुखव्यादानं हासकाले एव नेत्रनिमीलनं। सम्यक्। एवञ्च व्यादाननेत्रनिमीलनयोः कालकत्वाभावात् कथं क्त्वा प्रत्ययः इत्याक्षेपः इति। नाम
त्वाप्रत्ययः कथं सम्भवति इति आक्षेपः वर्तते। एवं खलु? वस्तुतः व्यादाय इत्यत्र तु तत्र वि आङ् इति एतद् उपसर्गद्वयपूर्वकतया दा धातुः ग्राह्यः न वा? निमील्य इत्यत्र तु नि इति पूर्वकत्वात् मी धातुः ग्राह्यः खलु? नैव, मील मील इति धातुः, निमील्य, सम्यक्। आं, तर्हि प्रकृते तदेव, नाम प्रकृते स्वापहासपूर्वकालकत्वाभावात् कस्य कृते उक्तं? पुनः पुनः एकवारं व्याख्यातुः पङ्क्तिं पश्यामः। स्वापकाले एव मुखव्यादानं, सम्यक्। हासकाले एव नेत्रनिमीलनं, नाम युगपद् जायते खलु। एवञ्च व्यादाननेत्रनिमीलनयोः स्वापहास, नाम क्रमशः यथासङ्ख्यमत्र सम्बन्धः ज्ञेयः पङ्क्तौ। स्वापहासपूर्वकालत्वाभावात् कथं त्वा प्रत्यय आक्षेपः समाधत्ते व्यादानेति। समाधानम् आदौ मूले शृणुमः। तत्र कथयति, व्यादाननिमीलनोत्तरकाले अपि स्वापहासयोः अनुवृत्तेः तदंशविवक्षया भविष्यति। एवं खलु? अस्य अभिप्रायः कः नाम, तत्र व्यादाननिमीलयोः, नाम यदा व्यादानं भवति मुखस्य, अपि च निमीलनयोः, अपि च निमीलनं यद्भवति ततः परं च, नाम व्यादानानन्तरं निमीलनानन्तरं चापि कथयति स्वापहासयोः अनुवृत्तेः, नाम मुखव्यादानानन्तरमपि स्वापः भवति खलु। एवमेव नेत्रनिमीलनानन्तरमपि हासभङ्गिमा कश्चन मुखे भवति खलु, नाम अथवा हासः भवति खलु। हासयोः अनुवृत्तेः, नाम तयोः अनुवर्तनं भवति खलु, न वा? तदंशविवक्षया भविष्यति। अतः तत् परतः, नाम व्यादानानन्तरमपि स्वापः भवति, अपि च नेत्रनिमीलनानन्तरमपि हासः भवति इति कृत्वा उत्तरवर्तिनी क्रिया तत्र सद्यः झटिति न समाप्यते। अतः तां क्रियां पुरस्कृत्य प्रकृते पूर्वकालिकीया क्रिया वर्तते, व्यादानक्रिया निमीलनक्रिया च, तत्र क्त्वा प्रत्ययः सम्भवति। तद्वाचकात् धातोः क्त्वा प्रत्ययः सम्भवति इति युक्त्या अत्र क्त्वा प्रत्ययः साध्यते। सम्यक्। व्याख्याता अत्र किं कथयति इति अधुना पश्यामः। यद्यपि स्वापहसनोत्पत्त्युत्तरकाले व्यादाननिमीलने न तु तत्पूर्वकालके, तथापि व्यादानोत्पत्त्युत्तरकाले निमीलनोत्पत्त्युत्तरकाले अपि स्वापहासौ अनुवर्तेते। तत्र स्वापोत्पत्तिकालीनव्यादानस्य हासोत्पत्तिकालीननिमीलनस्य च तत्कालीन स्वापहासपूर्वकालकत्वाभावे अपि तदुत्तरकालानुवृत्तस्वापहासापेक्षया पूर्वकालकत्वसत्त्वात् त्वा प्रत्ययः इत्यर्थः। सम्यक्। तदेव मूले यः विषयः उक्तः सः विस्तृतीकृत्य उक्तः, तावदेव अस्तु। मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते इति इत्यादौ तु उपेत्य, तत्र उपेत्य इति ल्यबन्तम् अस्ति खलु। इत्यादौ तु समानकर्तृकता अविघाताय स्थितस्य इति इत्यादि अध्याहार्यम् इति। नाम उपेत्य इत्यत्र क्त्वा प्रत्ययः वक्तव्यः। तर्हि तत्र समानकर्तृकत्वं कथं, न वा? अपरा का अत्र क्रिया वर्तते? द्वयोः क्रिययोः समानकर्तृकत्वं कथम् इति तत्र अध्याहारबलात् उच्यते। तर्हि माम् उपेत्य यः स्थितः वर्तते तस्य स्थितस्य तु पुनर्जन्म न भवति। अतः स्थानक्रिया एका जायते, ततः प्राक् वर्धिनी क्रिया, तत्र उपगमनक्रिया,
जायते। अतः समानकर्तृकत्वं प्रकृतिद्वयोः क्रिययोः, नाम यः तिष्ठति सः, यः उपैति सः च, उभयोः क्रिययोः समानकर्तृत्वं भवति इति कृत्वा प्रकृते पूर्वकाले क्त्वः, समासेन हि पूर्वकाले इत्यनेन क्त्वा प्रत्ययः भवत्येव, तस्य लेवादिकं कृत्वा अयमपि प्रयोगः तत्र सिद्धः भवति इति तत्र उच्यते। सम्यक् इति नाम तद् पद्येषु अध्याहारबलादपि विशिष्टानि कार्याणि साध्यन्ते इति भावः भवतु इति एतावान् विशेषः अत्र सुसम्पन्नः। इदानीम् अग्रे विशिष्टः कश्चन प्रत्ययः अस्माभिः पठ्यते। त्वाप्रत्ययस्य विषयः इतोपि न सम्पन्नः, त्वाप्रत्ययः अग्रे सम्बद्धः अस्ति, परन्तु अन्यः प्रत्ययः इदानीम् आगतः वर्तते, त्वाप्रत्ययसहितः। तत्र सूत्रम् इदानीम् अग्रिमं वयं पठामः। तत्र आभीक्ष्ण्येणमुल् च इत्युच्यते। मूले व्याख्यायाञ्च सूत्रं यद्दृश्यते। आभीक्ष्ण्ये इति सप्तमी विभक्तेः एकवचनान्तं भवति, णमुल् इति प्रथमान्तं भवति, च इति तु अव्ययं भवति। समीचीनं। तत्र व्याख्याता कथयति, समानकर्तृकयोः पूर्वकाल इत्युत्तरमिदं सूत्रं तदाह पूर्वविषये इति मूले पश्यन्तु। आभीक्ष्ण्यं नाम पौनःपुण्यम् इति अस्माभिः पूर्वं पठितमेव अस्ति, नित्यवीप्सयोः इत्यादि पठनवेलायाम् इति स्मरामि। अस्तु, तत्र कथयति, मूलसूत्रार्थः द्रष्टव्यः। पौनःपुण्ये द्योत्ये पर्वविषये, क्षन्तव्यः, दोषः जातः अस्ति लेखने, पूर्वविषये णमुल् स्यात् क्त्वा च। णमुल् इति प्रत्ययः भवति, क्त्वा इति प्रत्ययोऽपि भवति इति। अतः समानकर्तृकयोः पूर्वकाले तत्र सः विषयः प्रकृते सम्बद्धः भवति। व्याख्याता कथयति, यद्यपि वासरूपविधिना क्त्वा सिद्धः, स्त्र्यधिकारात् प्रागेव वासरूपविधिपक्षेऽपि, नाम स्त्र्यधिकारात् पूर्वमेव वासरूपविधिः भवति इति पक्षे अपि क्त्वा विधौ वासरूपवचनस्य वासरूपसूत्रभाष्ये प्रपञ्चितत्वात्, नाम भाष्ये तथा प्रपञ्चितं वर्तते, क्त्वा विधौ वासरूपविधेः प्रवर्तनं भवत्येव इति। सम्यक्। तथापि कथयति, विभाषाग्रे प्रथमे इति सूत्रे उभयोः विधानाय चकारः। तत्र च अग्रे भोजं व्रजति देवदत्तः अग्रे भुक्त्वा इत्यादौ देवदत्तकर्तृकभोजने यज्ञदत्तादिकर्तृकभोजनापेक्षया पूर्वकालत्वम् अग्रादिशब्देन बोध्यते, न तु व्रजनादिक्रियापेक्षया पूर्वकालत्वं। ततश्च समानकर्तृकयोः इति क्त्वा प्रत्ययस्य तत्र न प्रसक्तिः, नापि विभाषाग्रे इत्यनेन आभीक्ष्णे तत्र अप्राप्तविधिः इति युज्यते। आभीक्ष्णे पूर्वविप्रतिषेधेन आभीक्ष्णे णमुल् च इत्यस्यैव प्रवृत्तेः इष्टत्वात् इति शब्देन्दुशेखरे विस्तरः तत्र विस्तरेण उक्तं वर्तते इति भावः। अस्तु, चकारग्रहणं कुतः इति अत्र विचारितं, तावदेव शेखरग्रन्थं पुरस्कृत्य भवतु नाम। सम्यक् सूत्रार्थः अस्माकं बुद्धौ अस्ति। पौनःपुन्ये द्योत्ये पूर्वविषये, नाम समानकर्तृकयोः पूर्वकाले इत्यत्र यः विषयः उक्तः तत्र, परन्तु पौनःपुन्यम् अत्र नाम आभीक्ष्ण्यम् अत्र अपेक्षितं वर्तते, तदा एव अयं णमुल् भवति, पक्षे क्त्वा इत्यपि भवति। सम्यक्। ततः अग्रे कथयति, द्वित्वं मूले
व्याख्याता अपि कथयति द्वित्वमिति तदेव अधुनैव मया यत् स्मृतमासीत् तत् सूत्रमागतमेव नित्यवीप्सयोः इत्यनेन इति शेषः। तत्र वीप्सा इत्येतस्य आभीक्ष्ण्यं नाम तत्र आभीक्ष्ण्यम् इति अर्थः भवति इति अस्माभिः पठितमासीत्। आभीक्ष्ण्यं च पौनःपुण्यम् इति चापि अस्माभिः तत्र दृष्टम् आसीत्। सम्यक्। ततः अग्रे वयं उदाहरणं पश्यामः। आदौ तत्र किमस्ति? स्मारं स्मारं नमति शिवं स्मारं स्मारं नमति। तर्हि अत्र स्मृचिन्तायाम् इति धातुः भवति। स्मृधातोः णमुल् भवति। णमुलः णकारस्य इत्संज्ञा भवति। लकारः इत्संज्ञकः अस्ति। अम् इति अवशिष्यते। णकारग्रहणं तु वृद्ध्यादिनिमित्तकं वर्तते। लित्करणं च स्वरे वैशिष्यम् उत्पादयति। सम्यक्। अतः तत्र स्मृ अम् इत्यवस्थायां तत्र तन्नाम अचोन्यणिति इत्यनेन वृद्धिः भवति। औरण् रपरः इति रपरः सती सा च भवति। स्मार् अम् स्मारम् इति सिद्ध्यति। अत्र एकवचनान्ततया रूपं न भवति। आभीक्ष्णे चेत् नित्यवीप्सयोः इत्यनेन द्वित्वं भवति। अतः स्मारं स्मारम् इति भवति। स्मारं स्मारं नवति शिवम्। सम्यक् इति अस्ति अत्र विशेषः। अपि च मान्तम् अस्य वर्तते अव्ययस्य इति चेत् कृद्यो मान्तः एजन्तः च तस्य अव्ययसंज्ञा भवति इति कृन्मेजन्तः इत्यत्र अस्माभिः पठितं वर्तते। क्त्वा प्रत्ययान्तस्यापि अव्ययत्वं भवति इत्यपि अस्माभिः अव्ययप्रकरणे सुष्ठुतया पठितं वर्तते। अतः स्मारं स्मारम् इति अव्ययं भवति। सम्यक्। स्मृत्वा स्मृत्वा तर्हि अस्मिन् आभीक्ष्ण्ये पक्षे क्त्वा प्रत्ययोऽपि भवति खलु। अतः स्मृत्वा स्मृत्वा नवति शिवं व्याख्यातः कथयति नवति शिवम् इति अनुषज्यते। नाम तस्य अनुषङ्गः तत्र भवति इत्युच्यते। सम्यक्। ततः च अग्रे अग्रिमः प्रयोगः भवति पायं पायं। सम्यक्। तर्हि तत्र कः धातुः? पानार्थकः धातुः भवति। तस्मात् ऋणमुल् व्याख्यातः कथयति आतो युक्चण् कृतोः इति युकु। जलं पायं पायं पिपासा उपशाम्यते। एवं किमपि कथा व्यसनी मदिरां पायं पायं शरीरं नाशयति पुनः पुनः पीत्वा इति भावः। जिज्ञासुः ज्ञानामृतं पायं पायं मोक्षं साधयति। एवं प्रयोगः शक्यन्ते। अस्तु। भोजं भोजम् अपि च पायं पायम् इत्यत्र पक्षे पीत्वा पीत्वा इत्यपि द्रष्टव्यं। तत्र क्त्वा प्रत्यये परतः ईत्वं भवति। नाम क्त्वा प्रत्ययः अपि पक्षे भवति। सः न विस्मर्तव्यः। भोजं भोजम् इत्यस्ति। तर्हि भुज इति धातुः भवति। अणमुल् भवति। लघुपदगुणः भवति। भोज अम् भोजं भोजं पक्षे भुक्त्वा भुक्त्वा। सम्यक्। श्रावं श्रावं श्रु धातुः श्रवणार्थकः। अचोन्यणिति इत्यनेन वृद्धिः भविष्यति। श्रौ अम् आवादेशः श्राव अम् श्रावं श्रावम्। शिष्याः श्रावं श्रावं गुरुं श्रावं श्रावं ज्ञानवर्धनं कुर्वन्ति। एवं वाक्यप्रयोगः शक्यते। ततः चिण्णमुलोर्दीर्घोऽन्यतरस्याम् इति सूत्रं पूर्वं पठितं खलु। तत्र तत् स्मारयति। कथयति व्याख्याता इङ्गितं करोति। वा दीर्घ इति मूले पश्यामश्चेत् तत्रुच्यते चिण्णमुलोः इति णमुल् परे णौ वा दीर्घः। सम्यक्।
नाम तादृशः णिच् परतः यदि भवति, यस्मात् परतः णमुल् भवति, ततः विकल्पेन दीर्घः भवति इत्युच्यते तेन सूत्रेण। सम्यक्। लक्ष्यम् अस्ति गामं गामं गमं गमम् इति रूपद्वयं साधनीयं। तत्र व्याख्याता कथयति गमेर्ण्यन्तात् णमुलि नाम गम् धातुः भवति, तस्मात् सूत्रात् णिच् प्रत्ययः क्रियते, उपधावृद्धिः जायते, णौ वा दीर्घः नैव अमन्तत्वात् वस्तुतः तत्र ह्रस्वः भवति। जनीजृष इत्यादि सूत्रं वर्तते खलु। अतः तत्र गमि इति जायते, णन्तात् णमुल् भवति, आभीक्षणे णमुल् च। सम्यक्। चिण्णमुलोर्दीर्घोऽन्यत्रस्यामित्यनेन सूत्रेण विकल्पेन दीर्घः भवति। अतः प्रकृते तत्र णमुल् परतः अस्ति, ततः पूर्वं णिच् अपि अस्ति, अतः गम् इत्यत्र यः गकारात् परतः अकारः वर्तते तस्य विकल्पेन दीर्घः भवति। तद् व्याख्याता कथयति गमेर्ण्यन्ताण्णमुलि मितां ह्रस्वः इति ह्रस्वे कृते। तेन ह्रस्वः भवति। अतः मित् अयं धातुः वर्तते। मित्वञ्च अस्य जनी जृष क्नुसरो क्नुस् क्नुरञ्जोमन्ताश्च इत्यादिकं सूत्रं पूर्वं पठितं खलु। तेन प्रायः अमन्तत्वात् मित्वं भवति, मितां ह्रस्व इत्यनेन ह्रस्वः भवति। अतः कथयति किं कथयति चिण्णमुलोः इति दीर्घविकल्प इत्यर्थः। चिण्णमुलोः इत्यनेन तत्र विहितस्य दीर्घस्य विकल्पः भवति। सम्यक्। नवः। ततः अग्रे उच्यते व्यवस्थितेति। अस्तु, दीर्घविकल्पे सति गामं गामं गमं गमम् इति स्पष्टं खलु। तावदेव। गमनं कारयित्वा कारयित्वा इति भावः। तर्हि क्त्वः पक्षे गामयित्वा गमयित्वा गमयित्वा इति वक्तव्यम्। ण्यन्तात् मया उच्यमानम् अस्ति। अस्तु। ततः अग्रे कथयति व्यवस्थितेति। अस्तु, आदौ मूले पश्यामः किं कथयति। विभाषा चिण्णमुलोः इति नुं वा। सम्यक्। कस्य लब्धधातोः। सम्यक्। चिण् अथवा णमुल् प्रत्ययः परतः भवति, तदा लभधातोः विकल्पेन नुं भवति इति सूत्रस्य अर्थः यः वर्तते। तस्य सूत्रस्य अत्र स्मरणं कारयन् अस्ति। सूत्रं पूर्वं पठितं वर्तते। अतः तत्र लभधातोः णमुल् लभ नुं विकल्पेन भवति। नुमः पक्षे लम्भम् इति भवति। नुमभावपक्षे लाभं लाभं नाम उपधा दीर्घः भवति, लाभं लाभम् इति भवति। ततः लाभं लाभम् इत्यनेन मूले इत्यनन्तरं मूले इत्येतदनन्तरं मूले पूर्णविरामः स्थापनीयः। तदा व्यवस्थितेति इत्युच्यते। मूले पश्यामः व्यवस्थितविभाषयोपसृष्टस्य नित्यं नुम् इति। नाम उपसर्गपूर्वकत्वं यदा भवति तदा नित्यतया नुं वक्तव्यः। उपसृष्टस्य नाम व्यवस्थितविभाषया उपसृष्टस्य नाम उपसृष्टः यदि अयं लभ इति धातुः भवति, उपसृष्टः नाम उपसर्गसहितः यदि भवति तदा तदेव व्याख्याता कथयति व्याख्यानादिति भावः उपसृष्टस्य इति उपसर्गपूर्वस्य इत्यर्थः। सम्यक्। अतः प्रलम्भम् इति नित्यतया नाम उपसर्गपूर्वकत्वं वर्तते इति कृत्वा नित्यतया नुं भवति। प्रलम्भम् इति भवति इति भावः। सम्यक् इत्यस्ति। ततः अग्रे व्याख्याता कथयति जागृधातोः णमुलि वृद्धिमाशङ्क्याः जागृ इति जाग्रो विचिण्णलङित्सु इति सूत्रं पूर्वं पठितं वर्तते। तेन गुणः भवति। सम्यक्। अतः जागृ णमुल् यदि अयं गुणः नारब्धः स्यात् तदा तु गृ
जागृ इत्यत्र यः ऋवर्णः अस्ति तस्य ऋवर्णस्य स्थाने वृद्धिः स्यात्। जाग आर् अम् जागारं जागारमिति नष्टं रूपं भवति स्म। सम्यक्। अतः गुणे सति जागरन् जागरम् इति भवति। तर्हि गुणः भवति इति कृत्वा ऋवर्णस्य स्थाने अ इति रेफः रपरः सन् आगच्छति। जागर् अम् जागरम् इति सिद्ध्यति। नित्यवीप्सयोः इति कृत्वा जागरन् जागरम् इति तत्र लभ्यते। सम्यक्। ण्यन्तस्याप्येवम् इति कथयति। कुतः कथयति? जागृधातोः णौ वृद्धिं बाधित्वा जाग्रो विचण्णलङित्सु इति गुणे णिलोपे जागरम् इत्येव रूपम् इति भावः। अतः तत्र जागरयाम् इति किमपि अनिष्टं न कर्तव्यं, समानमेव रूपं भवति इति जाग्रो विचण्णलङित्सु इत्येतस्य प्रवृत्तिकारणात् इति भावः। सम्यक्। ततः अग्रिमं सूत्रं वयम् अधुना पठामः। अग्रे सूत्रं भवति न यद्यनाकाङ्क्षे इति। सम्यक्। तत्र न इति अव्ययपदं भवति। यदि इत्यपि अव्ययपदं भवति। अनाकाङ्क्षे इति सप्तमीविभक्तेः एकवचनान्तं भवति। न आकाङ्क्षः अनाकाङ्क्षः तस्मिन् अनाकाङ्क्षे। आकाङ्क्षति इति आकाङ्क्षः। न आकाङ्क्षः अनाकाङ्क्षः। सूत्रमिदं तृतीयाध्यायस्थं वर्तते। चतुर्थः च पादः वर्तते। सम्यक्। अतः तत्र किं किम् अनुवर्तते इति द्रष्टव्यम्। तत्र तदेव नाम णमुल् इति। कुतः? आभीक्ष्ण्येणमुल् च। ततः साक्षात् अव्यवहितम् अग्रिमम् इदं सूत्रं भवति खलु, त्रयोविंशं सूत्रं। ततः णमुल् इत्यनुवर्तते। किञ्च समानकर्तृयोः पूर्वकाले इति सूत्रं क्त्वा इति च अनुवर्तते। धातोः प्रत्ययः परश्च इति सर्वम् अत्र सम्बध्यते एव। यथा धातोः प्रत्ययविधानस्य प्रकरणं वयं पठन्तः स्मः। समीचीनं। तत्र व्याख्याता कथयति यथा प्राप्तमिति। अस्तु, मूले पश्यामः तु सूत्रार्थं। यच्छब्दः उपपदे पूर्वकाले यत्प्राप्तः तन्न यत्र पूर्वोत्तरक्रिये तद्वाक्यम् अपरं नाकाङ्क्षति चेत्। सम्यक्। तत्र अस्य सूत्रार्थस्य स्पष्टीकरणात् पूर्वं मया यः कश्चन दोषः आचरितः तत् परिष्कर्तुम् इच्छामि। यदि इति यत् पदम् अस्ति खलु, तत् पदम् अव्ययं नास्ति। यद् इति दकारान्तः यः शब्दः वर्तते, सर्वनामशब्दः, तस्य सप्तम्यन्तं तद् वर्तते। प्रकृतेः अनुकरणं विधाय शब्दः सः निर्दिष्टः वर्तते। सम्यक्। अतः तत् बुद्धौ स्थापयामः। ततः अधुना सूत्रार्थचर्चां कुर्मः। पश्यन्तु, यदि इति सप्तम्यन्तम् अस्ति, अतः तत्रोपपदं सप्तमीस्थं तस्य उपपदत्वं भवति। अतः तत्र मूले किमुक्तं? यच्छब्दे उपपदे, नाम यद् इति शब्दः उपपदभूतः यदा भवति तदा पूर्वकाले यत् प्राप्तं तन्न। तर्हि पूर्वकाले किं प्राप्तं तद् व्याख्याता स्पष्टीकरोति। क्त्वाणमुल् चेत्यर्थः, यत् प्राप्तमिति क्त्वाणमुल् चेत्यर्थः। सम्यक्। तन्न भवति। सम्यक्। यत्रेति व्याख्याता कृते यत्रेति मूले उक्तं खलु, यत्र पूर्वोत्तरक्रिये तद्वाक्यम् अपरं नाकाङ्क्षति चेत्। एतत् सरलतया कथयामि यदि, तर्हि यत्र चेत् अर्थात् यदि पूर्वक्रिया अपि च उत्तरक्रिया या वर्तते, तत्र अन्यस्य वाक्यस्य आकाङ्क्षापरकम् अन्यत् किञ्चन वाक्यं न भवेत्। तद् व्याख्याता कथयति यत्रेति यस्मिन् वाक्ये पूर्वोत्तरकालिकक्रियापदे स्तः। सम्यक्। पूर्वकालिक
क्रियापदं किञ्चन वर्तते, उत्तरकालिक किञ्चन क्रियापदं वर्तते। तद्वाक्यं वाक्यान्तरं नाकाङ्क्षति चेत् इत्यर्थः। नाम वाक्यान्तरस्य आकाङ्क्षां न करोति चेत् इति भावः। इतोपि स्पष्टीकृत्य कथयति, पूर्वोत्तरकालिकक्रियापदद्वययुक्तं वाक्यं वाक्यान्तरं नाकाङ्क्षति चेदिति यावत् इति सूत्र नाम उदाहरणे इतोपि स्फुटीभविष्यति। दलकृत्यं यदि स्यात् तदा तु इतोपि स्फुटीभविष्यति भवतु इति यावत् सम्यक्। आम्, तर्हि उदाह्रियते, यदयं भुङ्क्ते ततः पठति, यत् इति अव्ययं। सम्यक्, वाक्यारम्भादिषु प्रयुज्यते। यदायं भुङ्क्ते ततः परं पठति इत्यर्थः। वस्तु पर इत्यत्र विसर्गोऽपि नास्ति, अनुस्वारोऽपि नास्ति, वस्तुतः अनुस्वारः स्थापनीयः। यदायं भुङ्क्ते नाम यदा एषः भोजनं कृतवान् भवति, ततः परम् एषः पठति, तर्हि प्रकृते यदिति उपपदं वर्तते। अपि च पूर्वोत्तरकालिकक्रियापदे अपि स्तः, भुङ्क्ते, पठति। अपि च तद्वाक्यं वाक्यान्तरं नाकाङ्क्षति, नाम इदं यद्वाक्यं वर्तते, यदयं भुङ्क्ते ततः परं पठति, अत्र वाक्यान्तरस्य आकाङ्क्षा अपि नास्ति। व्याख्याता कथयति, इदमेकं वाक्यं भुजि पठि क्रियापदद्वययुक्तं न, एवं खलु, युक्तं, पुनः पठामि, इदं वाक्यं भुजि पठि क्रियायुक्तं यद् वर्तते न वाक्यान्तरम् आकाङ्क्षति इति भावना। अन्यस्य कस्यचित् वाक्यस्य आकाङ्क्षां न करोति इति अर्थः। एवमस्ति। मूले कथयति, इह त्वाणमुलौ न। सम्यक्। इदानीं दलकृत्ये इतोपि नाम अन्यस्य वाक्यस्य आकाङ्क्षा कथं भवति तद् दलकृत्ये इतोपि स्फुटीभविष्यति, नाम प्रत्युदाहरणे स्फुटीभविष्यति। तत्र कथयति, अनाकाङ्क्षे किं यदयं भुक्त्वा व्रजति ततो धीते। नाम यदयं भुक्त्वा व्रजति वा न वा, व्याख्याता अपि कथयति, भुजि व्रजि क्रियापदद्वययुक्तं वाक्यं। सम्यक्। ततः अधीते इति वाक्यान्तरम् आकाङ्क्षति इति। नाम यदयं भुक्त्वा व्रजति, व्रजनं कृत्वा पुनः किं करोति इति खलु, तत्र आकाङ्क्षा जायते। अतः तत्र उच्यते ततः अधीते। ततः अधीते इति वाक्यान्तरस्य आकाङ्क्षां करोति। नात्र अयं निषेधः इति भावः। अयं निषेधः नाम नयद्यनाकाङ्क्षे इति अयं निषेधः प्रकृते न प्रवर्तते इति भावः। नाम अत्र क्त्वा प्रत्ययः भवत्येव इति भावः। सम्यक्। इति नयद्यनाकाङ्क्षे इति सूत्रस्थः कश्चन विशेषः भवति। सम्यक्। इदानीम् अव्यवहितमेव साक्षात् अग्रिमं सूत्रं पठ्यते। तत्सूत्रम् इदानीं वयं पश्यामः। नाम अष्टाध्याय्याम् अव्यवहितमेव अग्रिमं सूत्रम् अधुना पठामः। व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति। विभाषाग्रे, मूले पश्यामश्चेत् विभाषाग्रे प्रथमपूर्वेषु इत्यस्ति। सम्यक्। तत्र विभाषा इति प्रथमान्तं पदं भवति। अग्रे प्रथमपूर्वेषु इति सप्तमीविभक्तेः बहुवचनान्तं भवति। व्याख्याता कथयति, अग्रे प्रथमपूर्व येषां द्वन्द्वः नाम इतरेतरयोगद्वन्द्वः भवति। अग्रे इति अव्ययम् इति च कथयति। एदन्तत्वं वा निपातनात्, नाम अग्रे इति शब्दस्य एदन्तत्वं वा अत्र निपातनात् अवगन्तव्यम्। अनुवृत्तिविषये मूले एव विचारः अत्र क्रियमाणः अस्ति। आभीक्ष्ण इति नानुवर्तते। एतच्च भाष्ये स्पष्टं, नाम प्रयोगवशादेव अत्र आभीक्ष्णे इत्येतस्य अनुवर्तनं न भवति। सम्यक्। तर्हि समानकर्तृकयोः पूर्वकाले इति सूत्रं नाम तत्र अलङ्खल्वोः प्राचान्देशे
प्राचाङ्क्त्वा इत्यतः क्त्वा इति आभीक्ष्ण्यणमुल् च इत्यतः णमुल् इति तु अनुवर्तते एव। धातोः प्रत्ययः परश्च इति चापि अत्र अनुवर्तन्ते अधिकाराः। सम्यक्। सूत्रार्थः मूले उच्यमानः अस्ति। कथयति एषु उपपदेषु समानकर्तृकयोः पूर्वकाले क्त्वाणमुलौ वा स्तः इत्युच्यते। तर्हि इतः परम् आभीक्ष्ण्यं यदि नास्ति, पौनःपुण्यं यदि नास्ति, तर्हि नित्यवीप्सयोः इत्यनेन द्वित्वमपि प्रकृते न शङ्क्यं। सम्यक्। तर्हि तत्र उदाह्रियते अग्रे भोजं व्रजति मूले। सम्यक्। अग्रेति उपपदभूतः अत्र वर्तते शब्दः इति कृत्वा अणमुल् प्रत्ययः भवति समानकर्तृकयोः पूर्वकाले इति अर्थे। अग्रे भोज, तर्हि भुजधातोः अणमुल् पुगन्तलघुपदस्य च इत्यनेन गुणः भवति भोजम् अव्ययमिदं। क्त्वा अपि भवति खलु, अतः अग्रे भुक्त्वा व्रजति इति शेषः तत्र अनुषङ्गः कर्तव्यः। अग्रे भुक्त्वा व्रजति। सम्यक्। ततः अग्रे उदाह्रियते प्रथमं भोजं। व्याख्याता कथयति प्रथमं भोजमिति, प्रथमम् इति क्रियाविशेषणं भवति। सम्यक्। अग्रे इति उपपदे सति उदाहरणं पठितं, प्रथमम् इति च वर्तते। प्रथमं भोजं व्रजति नाम प्रथमं भुक्त्वा गच्छति इति वा तत्र द्रष्टव्यं। सम्यक्। प्रथमं भुक्त्वा पक्षे नाम क्त्वापि भवति। पूर्वं भोजं, पूर्वं भुक्त्वा इति अस्ति खलु मूले। व्याख्याता कथयति पूर्वमिति क्रियाविशेषणं, प्रकृते पूर्वमिति क्रियाविशेषणं भवति। पूर्वं भूतः इत्यादिषु पठितं खलु, तदुक्त इत्यस्ति। आम्। ततः अग्रे पूर्वं भुक्त्वा, अस्तु। पक्षे लडादयः। व्याख्याता कथयति पक्षे इति कथयति क्त्वाणमुलौ तावत् अव्ययकृत्वार्थकौ इति। एवं किल। सूत्रार्थे वा इत्युक्तं खलु, विभाषा इति आरब्धः अस्ति एषः। अतः तर्हि पक्षे किम् इति चेत् लडादयः भवन्ति इत्युच्यते। अस्तु। व्याख्यातारं पश्यामः। क्त्वाणमुलौ तावत् अव्ययकृत्वार्थकौ, अव्ययकृत्वं कृदन्तत्वेन अव्ययत्वम् अत्र सम्पन्नं भवति। तदर्थमत्र क्त्वाणमुलौ विधीयेते। यदा तु कर्तृविवक्षा तदा लडादयः इत्यर्थः। तर्हि तत्र उदाहरणं किम्? अग्रे भुङ्क्ते ततो व्रजति। अस्तु इत्येव, नाम भुङ्क्ते लट् अस्ति, व्रजति इत्यपि लट् अस्ति। अस्तु। भुङ्क्ते इत्यत्रैव लटः लट् विकल्प्यते त्वा अणमुलाभ्याम्, अणमुल्भ्याम्। येन अग्रे उच्यते ननु अग्रे प्रथमपूर्वपदेषु। व्याख्यातारं पश्यन्तु। अग्रे प्रथमपूर्वपदेषु क्त्वाणमुलौ परत्वात् आभीक्ष्ण्ये अपि स्याताम्। एवं खलु। एषु उपपदेषु क्त्वाणमुलौ परत्वात् आभीक्ष्णे अपि स्याताम् इत्यतः आभीक्ष्णे तु पूर्वविप्रतिषेधेन। सम्यक्। मूले पश्यन्तु। आभीक्ष्णे तु पूर्वविप्रतिषेधेन नित्यमेव विधिः इति। सम्यक्। अग्रे भोजं व्रजति व्याख्यानादिति भावः। भुक्त्वा भुक्त्वा इति पक्षे क्त्वा प्रत्ययोऽपि भवति। तर्हि एतां पङ्क्तिं पठित्वा संशयः स्यात्, यत् पूर्वमुक्तं खलु आभीक्ष्ण्ये इति नानुवर्तते। एवं खलु। इति चेत् अस्मिन् विकल्पविधौ आभीक्ष्ण्ये इति नानुवर्तते इति भावः न वा। अतः तानि उपपदानि सन्ति अपि विवक्षा आभीक्ष्ण्यस्य वर्तते यदि, तर्हि तु पूर्वविप्रतिषेधेन प्रकृते नित्यमेव ऋणमुल् भवति, विकल्पः नास्ति इति भावः। सम्यक्। इति अत्र विशेषः भवति।
अग्रिमं सूत्रमधुना पश्यामः। तत्र व्याख्याता इङ्गितं करोति कर्मण्याक्रोशे, मूले सूत्रं पश्यामश्चेत् कर्मण्याक्रोशे क्रियः खमुञ् इति। तत्र कर्मणि इति सप्तम्यन्तं भवति, आक्रोशे इत्यपि सप्तम्यन्तं भवति, क्रियः इति पञ्चम्यन्तं भवति, खमुञ् इति प्रथमान्तं, प्रथमाविभक्तेः एकवचनान्तं भवति। धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र सम्पद्यन्ते। सम्यक्। तत्र व्याख्याता कथयति कर्मणि इति उपपदनिर्देशः। सम्यक्। आक्रोशे इति द्योत्यार्थः इति मत्वा व्याचष्टे। नाम आक्रोशे इति उपपदं मा चिन्तयन्तु, तत्र द्योत्यार्थः नाम आक्रोशः अर्थः अपेक्षितः, कर्म इति उपपदम् अपेक्षितं व्याख्यानात्। सम्यक्। व्याचष्टे कर्मण्युपपदे आक्रोशे गम्ये क्रियः खमु इति मूले सूत्रार्थः पठ्यताम्। कर्मण्युपपदे आक्रोशे गम्ये क्रियः खमुयि इति प्रत्ययः भवति। खमुय् इत्येतस्यापि अम् इत्येव अवशिष्यते, मुल् इतिवत्। परन्तु अत्र खित्करणस्य इञ्त्करणस्य च सन्ति प्रयोजनानि, तानि अनुपदमेव स्फुटीभविष्यन्ति। व्याख्यात् कथयति स्पष्टत्वान् न व्याख्येयम् इति भावः। किं न व्याख्येयम्? कर्मण्युपपदे आक्रोशे गम्ये क्रियः खमुयि स्यात् इत्युक्तम्। तर्हि व्याख्याता कथयति स्पष्टत्वात् न व्याख्येयम् एवं। परन्तु किं न व्याख्येयम् इति नोक्तवान् खलु। कः व्याख्यातुः अत्र अभिप्रायः स्यात्? यथा सर्वं मूले उक्तमेव खलु, कर्मण्युपपदे आक्रोशे गम्ये क्रियः खमुयि स्यात्। तर्हि सूत्रार्थः मूले तु दृश्यते एव। सूत्रार्थः यदि मूले न स्यात् अथवा मूले एवम् उक्तं स्यात् स्पष्टं, तदा एषा पङ्क्तिः व्याख्यातुः युज्यते स्म। का स्पष्टत्वान्न व्याख्येयं, नाम सूत्रं न व्याख्येयम् इति भावः। अस्तु, तथापि इतोपि किञ्चन स्वारस्यान्तरं व्याख्यातुः अत्र स्यात्, तर्हि अवश्यं भवन्तः सुधियः श्रोतारः तद् गृहीष्यन्त्येव इति अहं भावयामि। भवतु नाम उदाहरणं पश्यामः। चौरङ्कारम् आक्रोशति एवं खलु। तर्हि तत्र चौर इति उपपदे तदपि कीदृशं कर्मभूतम् उपपदं भवेत् तत्। ततः कृ धातुः खमुयः अम् इति अवशिष्यते। चौर कृ अम् धातोः गुणः चौर ङित्वा तत्र वृद्धिः भवति किल, चौण्यण् इति। चौर कार अम् चौरकारं। सम्यक् व्याख्यातः कथयति उपपदसमासे, नाम उपपदमदिङ्क्तेन उपपदसमासः भवति। अरुर्द्विषदजन्तस्य इति मुम्। सम्यक् इत्यस्ति खलु। अतः तेन मुम् भवति। चौरम कारं, मकारस्य अनुस्वारः चौरङ्कारं। चौरङ्कारम् आक्रोशति। नाम केचन वदन्ति खलु चौर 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 इति उच्चैः यदि चौरं पश्यन्ति ततः उच्चैः आक्रोशनं कुर्वन्ति खलु। तत्सन्दर्भे इदं कश्चन अन्यः प्रयुङ्क्ते, किं चौरङ्कारमाक्रोशति। सम्यक्। चौरमिति कर्म उपपदभूतं भवति, अतः अनुस्वारस्य परसवर्णविकल्पः अपि भवितुमर्हति। चौरङ्कारम् इति नकारयुक्तः अपि प्रयोगः अत्र शक्यते इति अहं चिन्तयामि। सम्यक्। मूले करोतिरुच्चारणे, अत्र करोति इति उच्चारणार्थे धातुः प्रयुक्तः वर्तते। चौरशब्दम् उच्चार्य इत्यर्थः। चौरशब्दम् उच्चार्य आक्रोश चौर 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 इति उच्चैः।
इति विशिष्टः प्रयोगः। तर्हि अत्र कर्म कर्म इति उपपदम् अन्यद् अपि स्वीकर्तुं शक्यते। आक्रोशः तु अपेक्षितः, क्रियते धातुश्चापेक्षितः। सम्यक् इति एतावान् विशेषः अत्र सूत्रे भवति। अग्रिमं सूत्रमादाय वयम् अग्रिमे पाठे उपस्थिताः भविष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहरतिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम्। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च कृदन्तप्रकरणस्यास्य उत्तरकृदन्तप्रकरणस्यास्य अस्माकं क्रमे एषः 21तमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।